अत्र वयम् अद्य समागताः स्म अस्मिन् आभासीये पटले सम्पूर्णानंद संस्कृत विश्वविद्यालयस्य व्याकरण विभागेन आरप्स्यमानायां व्याकरण दर्शन व्याख्यानमालायां प्रथम कुसुमे अस्मिन् व्याख्याने अत्र भवतां सर्वेषामपि स्वागतम् अहम् उत्थापयामि। अत्र तावत् सर्वस्यापि कार्यक्रमस्य मंगलेन आरम्भः वैदिकी रीतिः वर्तते इति कृत्वा वैदिकं मंगलाचरणम् अस्य कार्यक्रमस्य अनुष्ठातुम् अहम् आकारयामि। सम्पूर्णानंद संस्कृत विश्वविद्यालयस्य वेद विभागीयम् आचार्यं डॉक्टर विजय कुमार शर्मा महोदयं यत् सः आगत्य वैदिकेन मंगलाचरणेन कार्यक्रमस्यास्य मंगलं विदधातु इति। आचार्यः डॉक्टर विजय कुमार शर्मा महोदय। काया नश्चायित्रा भुवात ती सदा वृधस्स खा कया सचाय ठयौ हिम्मा वार्तो हाय कास्त्वा सत्यो मादानां मां हिष्ठो मात्सदन्धा सा औहो हाय दृढाचिदा रुजौ हिम्मा वासो हाय आभि शूना साखीना विता जराय नाओ हाय शतां भवा सियौ हिम्मा तायो ओ हाय ओम। धन्यवादाः। वेदानाम् उपब्रह्मणानि पुराणानि भवन्ति, अतः पौराणिकं मंगलम् आचरितुं सम्पूर्णानंद संस्कृत विश्वविद्यालयस्य व्याकरण विभागीयं छात्रं सुदर्शन शर्माणम् अहम् आकारयामि। सुदर्शन गौतम।
ओम नमामि। ओम श्री गुरुभ्यो नमः। ओम यौतौ शङ्खकपालभूषितकरौ मालास्ति मालाधरौ देवो द्वारवती श्मशाननिलयो नागारिगौ वाहनौ द्वित्रक्षौ वलिदक्षयज्ञमथनौ श्रीशैलजावल्लभौ पापं मे हरतां सदा हरिहरौ श्रीवत्सगङ्गाधरौ। धन्यवादाः। अद्य अस्माकं सर्वेषां सौभाग्येन अस्यां व्याख्यानमालायां प्रथमव्याख्यानं प्रदातुं काशी हिंदू विश्वविद्यालयस्य कलासंकायस्य आचार्याः, दर्शनविभागीयाः आचार्याः, आचार्य सच्चिदानंद मिश्र महोदयाः अस्माकं पुरतः उपस्थिताः सन्ति। अहम् एतेषां हार्दिकं स्वागतम् अभिनन्दनं च उपस्थापयामि। अथ च अस्मिन् कार्यक्रमे मुख्यातिथित्वेन अस्माकं पुरतः उपस्थिताः सन्ति कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य कुलपति महोदयाः, न्यायादि अनेक दर्शनेषु निष्णातमतयः आचार्याः श्रीनिवास वरखेडी महोदयाः। अहं तेषामपि स्वागतम् उपस्थापयामि। अस्य कार्यक्रमस्य अध्यक्षं वहन्तः सन्ति संपूर्णानंद संस्कृत विश्वविद्यालयस्य व्याकरण विभागस्य विभागाध्यक्षाः आचार्याः ब्रजभूषण ओझा महोदयाः। तेषाम् अध्यक्षेण अयं कार्यक्रमः सुशोभते। अहं तेषामपि स्वागतं व्याहरामि। अथ च अस्मिन् कार्यक्रमे विशिष्टाः महानुभावाः अन्येपि बहवः संयुक्ताः सन्ति। तेषु अन्यतमाः वर्तन्ते संपूर्णानंद संस्कृत विश्वविद्यालयस्य अर्थशास्त्र विभागाध्यक्षाः आचार्याः दिनेश गर्ग महोदयाः। तेषामपि अहं स्वागतं व्याहरामि। अस्य कार्यक्रमस्य सहसंयोजकत्वेन अद्य उपस्थिताः सन्ति आचार्याः बिल्वेश शास्त्री महोदयाः। तेषामपि अहं स्वागतं व्याहरामि। अन्येपि व्याकरण विभागीयाः सर्वेपि आचार्याः अत्र समुपस्थिताः वर्तन्ते। तेषामपि सर्वेषाम् अहं स्वागतं व्याहृत्य कार्यक्रमस्य अग्रिमं क्रमम् आरब्धुम् अथ च अद्य यदर्थं वयम् एकत्रीभूताः स्म, यत् संश्रोतुं वयम् एकत्र जाताः स्मः, तेषां तत्र आकरणम् अहं चिकीर्षामि। तत्र भवन्तः सच्चिदानंद मिश्र महोदयाः काशी हिंदू विश्वविद्यालये कलासंकाये दर्शन विभागे अध्यापनरताः। इमे महोदयाः भारतीय दर्शनानां पारंपरिकरीत्या अध्ययनं कृत्वा सम्यक् पारंगताः सन्ति इति तु निश्चप्रचं, परन्तु भारतीय दर्शनैः सह एतेषां ज्ञानं पाश्चात्यदर्शनेषु
अत्यन्तं सुदृढं वर्तते। भारतीय दर्शनानां पाश्चात्य दर्शनानां च सम्यक्तया ज्ञानवन्तः इमे वस्तुतः उभयोः दर्शनयोः साम्यं वैषम्यं सौष्ठवं दौष्ठवं वा सम्यक् ज्ञातुं समर्थाः अत्र भवन्तः वर्तन्ते। अत्र वयं सर्वेपि अद्य कृतार्थाः स्म एतेषां व्याख्यानश्रवणाय। इमे महोदयाः अस्माभिः प्रार्थिताः व्याख्यानं अस्य कार्यक्रमस्य दर्शनव्याख्यानमालायाः प्रथमव्याख्यानदातृत्वेन प्रार्थिताः अत्यन्तं सहर्षं अस्माकं प्रार्थनां स्वीकृत्य अत्र उपस्थिताः सन्ति। अहम् आचार्यान् सच्चिदानंद मिश्र महोदयान् प्रार्थये यद् स्वकीय व्याख्यानेन अस्मान् आप्लावयन्तु इति। आचार्याः सच्चिदानंद मिश्र महोदयाः। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। सम्मान्याः मित्रमणयः, अस्य कार्यक्रमस्य मुख्यातिथित्वेन समुपस्थिताः आचार्याः कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य कुलगुरवः प्रोफेसर श्रीनिवास वरखेड़ी महोदयाः, अस्य कार्यक्रमस्य अध्यक्षं निर्वहन्तः प्रोफेसर ब्रजभूषण ओझा महोदयाः, समुपस्थिताः देश-देशान्तरतः अनेके विद्वांसः, श्रोतारश्च। अहमद्य प्रार्थितः व्याकरणशास्त्रस्य दार्शनिकं स्वरूपम् इति विषयम् अवलम्ब्य किमपि वक्तुम्। यद्यपि अहं वैयाकरणः नास्मि, यद्यपि केचन ग्रन्थाः व्याकरणस्य अधीताः मयापि, श्रीमतां रामप्रसाद त्रिपाठी महोदयानां सान्निध्ये, श्रीमतां शालिग्राम मिश्र महोदयानां सान्निध्ये, श्रीमतां ब्रह्मदत्त मिश्र महोदयानां सान्निध्ये, परन्तु कालांतरे मदीया रुचिः न्याये अद्वैत वेदान्ते अथ च बौद्ध दर्शने संजाता, तथा च व्याकरण शास्त्रं तथा नैव परिशीलितं मया, परन्तु मित्रवर्याणां ब्रजभूषण ओझा महोदयानाम् आमन्त्रणं स्वीकृत्य किमपि वक्तुकामः अद्य भवतां समेषां पुरस्तात् समुपस्थितः। तत्र यदा व्याकरणशास्त्रस्य दार्शनिकं स्वरूपम् इति विषयम् आलोच्यते, तदा इमपि अवगन्तव्यं भवति यत् वयं सर्वस्यापि व्याकरणशास्त्रस्य दार्शनिकं स्वरूपं परिशीलयितुं नैव समुपस्थिताः स्मः। यतोहि सर्वासामपि भाषाणां व्याकरणं भवति। आंग्लभाषायाः अपि व्याकरणं भवति, हिंदी भाषायाः अपि व्याकरणं भवति, संस्कृत भाषायाः व्याकरणं भवति, अन्यासामपि भाषाणां व्याकरणं भवति। परन्तु व्याकरणशास्त्रस्य दार्शनिकं स्वरूपं यदा चिन्त्यते, विचार्यते, तदा इदं सर्वासामपि भाषाणां व्याकरणशास्त्रं यद्भवति तस्य दार्शनिकं स्वरूपं विवेचयितुं नैव प्रस्तूयते। किं कारणं? तत्र पाश्चात्यदर्शनेषु एका शाखा दृश्यते। सा शाखा प्रोच्यते फिलॉसफी ऑफ लैंग्वेज। तत्रैव किमपि विचार्यते फिलॉसफी ऑफ ग्रामर। व्याकरणस्य दर्शनं, तर्हि व्याकरणस्य दर्शनं तत्र यत् पठ्यते तद् वस्तुतः व्याकरणशास्त्रस्य दार्शनिकं स्वरूपं न भवति। यतोहि तत् व्याकरणं सर्वासामपि भाषाणां व्याकरणं भवति।
तत्र तावत् इदं चिन्त्यते यत् सर्वासु भाषासु किमपि अनुस्यूतं व्याकरणं भवति। यत् व्याकरणं धृत्वा गृहीत्वा अवगम्य कश्चन बालकः स्वल्पोऽपि सन् काञ्चन नवीनां भाषां गृह्णाति, तां नवीनां भाषाम् अवगन्तुं प्रयोक्तुं च पारयति, तस्य विवेचनं भवति फिलॉसफी ऑफ ग्रामर इति विषय। परन्तु अत्र यत् व्याकरणशास्त्रस्य दार्शनिकं स्वरूपं विविच्यते तत्र तावत् वस्तुतः संस्कृतव्याकरणशास्त्रस्य महर्षिणा पाणिनिना प्रवर्तितस्य अथ च कात्यायनेन पतञ्जलिना भर्तृहरिणा च परिष्कृतस्य व्याकरणशास्त्रस्य कीदृशं दर्शनं भवति, कीदृशं दार्शनिकं स्वरूपं भवति इति विवेचयितुं वयमत्र समुपस्थिताः। तत्र तावत् महाभाष्यस्य प्रारंभे महर्षिणा पतञ्जलिना उच्यते अथ शब्दानुशासनमिति। तर्हि तत्र अथ शब्दः भवति अधिकारवाची। अधिकारो नाम भवति प्रस्तावः, प्रारंभः। क्या उसको खोल रही हो? जब खोले बंद तावत् भवति लगाई हो। शब्दानाम् अनुशासनं। कीदृशं भवति शब्दानाम् अनुशासनम्? अथ शब्दानुशासनम् इति कृत्वा प्रारब्धं यद् व्याकरणशास्त्रं भवति तद् वस्तुतः व्याकरणमेव शब्दानुशासन पदाभिधेयं भवति। तर्हि तत्र शब्दस्य अनुशासनं प्रारभ्यते। किं तत् अनुशासनं प्रारभ्यते? किं तद् भवति व्याकरणं? तत्र व्याकरण विषये एवं प्रोच्यते व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः अनेन इति व्याकरणम्। अर्थात् शब्द व्युत्पत्ति बोधकं भवति व्याकरणम्। तस्य विषये तस्य व्याख्यानम् एवं कर्तुं शक्यते। प्रकृति प्रत्यय विभागवत्तया शब्दाः बोध्यन्ते। यत्र शास्त्रे प्रकृति प्रत्यय विभागवत्तया शब्दाः बोध्यन्ते तद् भवति व्याकरणम्। इदमेव वस्तुतः व्याक्रियन्ते इति पदेन प्रोच्यते। तत्र सर्वेषामेव पदानां प्रकृति प्रत्यय विभाग द्वारा प्रतिपादनं विधीयते। येषां पदानां तथा सारल्येन प्रकृति प्रत्यय विभागवत्तया प्रतिपादनं समुचितं न भवति, शक्यं न भवति, तेषामपि पदानां कयाचित् रीत्या निपातनाद् वा भवतु, उणादयो बहुलम् इति सूत्राधिकारेण वा भवतु, प्रकृति प्रत्यय विभागवत्तया तेषामपि पदानां विवेचनं क्रियते, तेषामपि पदानां व्युत्पत्तिः प्रतिपाद्यते। तर्हि वस्तुतः किं भवति व्याकरणं? तस्य विषये महाभाष्यकारेण पतञ्जलिना प्रोक्तम् लक्ष्य लक्षणे व्याकरणम्। एतद्द्वयम् एकीकृत्य यदा गृहीते भवतः, एतद्द्वयम् एकीकृत्य यदा गृहीतं भवति, लक्ष्यं च लक्षणं च तद् भवति व्याकरणम्। तर्हि वयं तावत् लक्षणानि आधारीकृत्य शब्दानां परिशीलनं कुर्मः। महर्षि पतञ्जल्यादयः तावत् लक्ष्यानि दृष्ट्वा किं किं तल्लक्ष्यं भवति तत्सर्वं लक्ष्यं दृष्ट्वा, अतएव ते उच्यन्ते लक्ष्यैकचक्षुष्काः। वयं तावत् भवामः लक्षणैकचक्षुष्काः। तर्हि तत्र वस्तुतः शब्दानां कथं कया रीत्या प्रतिपादनं भवति, कया रीत्या व्याकृतिर्भवति, कया रीत्या व्युत्पादनं भवति,
एतत् सर्वं व्याकरणे प्रतिपाद्यते, व्याकरणशास्त्रे प्रतिपाद्यते। अथ च कुत्र तावत् कस्य शब्दस्य प्रयोगः भवति, किं बोधयितुं, किं वा वर्तमानकाले कस्य लकारस्य प्रयोगः करणीयः, भविष्यत्काले कस्य लकारस्य प्रयोगः करणीयः, विधानं प्रतिपादयितुं कस्य लकारस्य प्रयोगः कर्तव्यः, शक्यतां बोधयितुं कस्य लकारस्य प्रयोगः कर्तव्यः, पुनश्च तद्धित प्रत्ययानां कृदन्त कृदन्तानां कुत्र प्रयोगः कर्तव्यः, एतत् सर्वं एतत् सर्वं तत्र व्याकरणशास्त्रे प्रतिपाद्यते। तर्हि एतस्य व्याकरणशास्त्रस्य दार्शनिकं किं स्वरूपं भवति, कीदृशं स्वरूपं भवति इति तावद् विचारणीयम्। तत्र वस्तुतः एवम् अवगन्तुं शक्यते यत् व्याकरणशास्त्रस्य प्रमुखतया द्वे दृष्टि भवतः, द्वौ आयामौ भवतः। एकस्तावदायामः भवति शब्दानां साधुत्व विधायकः आयामः, यत्र शब्दानां साधुत्व विधानं क्रियते प्रकृति प्रत्यय विभागद्वारा। द्वितीयस्तावदायामः भवति यत्र व्याकरणस्य या दार्शनिकी दृष्टिः भवति, यद् दर्शनं भवति तद् दर्शनं प्रतिपाद्यते। तर्हि व्याकरण दर्शनस्य प्रतिपादकं शास्त्रं विद्यते। कश्चन ग्रन्थः महत्वपूर्णः वाक्यपदीयनामकः विद्यते, भर्तृहरिणा प्रणीतः, यस्तावत् व्याकरण दर्शनमेव प्रतिपाद्यते। तत्र सर्वदर्शन संग्रहाभिधे ग्रन्थे पाणिनि दर्शन इति नाम्ना व्याकरण दर्शनं प्रतिपादितं। तत्र अस्य दर्शनस्य नाम पाणिनि दर्शनम् इति प्रतिपादितम्, उल्लिखितं विद्यते सर्वदर्शन संग्रहे। तत्रापि प्रामुख्येन इदमेव प्रतिपादितम् अस्ति यत् व्याकरणशास्त्रस्य कीदृशं स्वरूपं भवति, प्रकृति प्रत्ययादीनां प्रतिपादनम्, एतत् सर्वमपि तत्र प्रतिपाद्यते। तत्र दार्शनिक विचाराः ये भवन्ति ते तु अत्यन्तं संक्षेपेण प्रतिपादिताः। तदनन्तरं तावत् सांख्यदर्शनम् आयाति। तर्हि सर्वदर्शन संग्रहस्य ये अध्येतारः सन्ति ते इदं जानन्ति यत् सर्वदर्शन संग्रह नामके ग्रन्थे दर्शनानां सोपान क्रमेण स्थितिः प्रतिपादिता विद्यते। येन क्रमेण तत्र कस्मिंश्चित् सोपाने किमपि दर्शनम् आयाति, अन्यत् किञ्चित् दर्शनं तस्य सोपानस्य अग्रिमे सोपाने आयाति, अन्यत् किञ्चित् दर्शनं तस्यापि अग्रिमे सोपाने आयाति। अनया रीत्या सोपानक्रमेण सर्वेषामेव दर्शनानां स्थितिर्विद्यते। अन्तिमे सोपाने तावत् यत्तावत् चरमं लक्ष्यम् इति प्रतिपादितं विद्यते तद्भवति आचार्य शङ्करस्य अद्वैत वेदान्त दर्शनम्। तत्र तावत् इदं दर्शनं सांख्य दर्शनात् प्राक् प्रतिपादितमस्ति। अतएव इदं प्रतिपादनं यथा विद्यते तथा इदम् अवगतं भवति यत् माधवाचार्यस्य दृष्ट्या इदं दर्शनं तावत् सांख्य दर्शनात् अधस्तनं भवति। सांख्य दर्शनस्य अधस्तने सोपाने अवस्थितं भवति इदं दर्शनं, तावत् माधवाचार्यस्य दृष्टिः। अस्तु, तावत् किं भवति इदं व्याकरणदर्शनम्?
तत्र व्याकरणदर्शनस्य यद्यपि अहं व्याकरणदर्शने तथा प्रवीणतां कुशलतां च नैव अनुभवामि, अत्र तु वैयाकरणानां पुरस्तादहम् आहूतः व्याकरणदर्शनस्य दार्शनिकं स्वरूपं प्रतिपादयितुम्। तर्हि अतएव इदं निवेदनमस्ति मदीयं, यदि कुत्रचित् तर्हि वाक्यपदीयस्य प्रथमा कारिका भवति अनादिनिधनं ब्रह्म सर्व ब्रह्मतत्त्वं शब्दतत्त्वं यदक्षरं प्रवर्तते विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः। तर्हि इदं तावत् वस्तुतः साररूपेण व्याकरणदर्शन प्रतिपादकं भवति। अनादिनिधनं ब्रह्म, अनादिनिधनं यत्र आदिर्नास्ति निधनं नास्ति, नैवादिर् नैव निधनं, न विनाशः, तादृक् भवति ब्रह्म। तर्हि किं तद् ब्रह्म? शब्दतत्त्वं। तच्च शब्दतत्त्वं यत् अक्षरं भवति, अक्षरं ब्रह्म भवति। शब्दतत्त्वं यदक्षरं, यस्मात् यतः अर्थभावेन जगतः प्रक्रिया विवर्तते, तथा च इदं यथा प्रतिपाद्यते यथा च विवेचनम् अग्रे भवति, तथा इदम् आयाति यत् इदं यद् दर्शनं भवति तद् अद्वैत दर्शनम्। अर्थात् व्याकरण दर्शनमपि अद्वैतस्यैव प्रतिपादकं दर्शनं भवति। तत्रैव तावदेवं प्रोच्यते यत् अद्वैत दर्शनं वस्तुतः द्वैतस्य निषेधरूपं दर्शनं भवति। द्वैत निषेधपूर्वकम् एव अद्वैत प्रतिपादनं भवति। यथा तावत् अद्वैत सिद्ध्यादि ग्रन्थेषु एवं प्रतिपाद्यते यत् द्वैत मिथ्यात्व प्रतिपादन द्वारा किं वा द्वैत निषेध प्रतिपादन द्वारा अद्वैत सिद्धिर्भवति। तर्हि इदमपि दर्शनम् अद्वैत दर्शनं भवति। तर्हि अद्वैतवादी दर्शनानि अनेकानि तत्र सन्ति। एकं दर्शनं भवति आचार्य शंकरस्य वेदांत दर्शनम्, अपरं दर्शनं भवति इदमपि अत्यन्तं महत्त्वपूर्णम् अद्वैतवादी दर्शनं भवति काश्मीर शैव दर्शनम् इति नाम्ना प्रसिद्धं प्रत्यभिज्ञा दर्शनम्। इदमपि तावद् अवगन्तव्यं यत् सर्वदर्शन संग्रहाभिधे ग्रन्थे प्रत्यभिज्ञा दर्शनम् इति कृत्वा अपि एकं दर्शनं प्रतिपादितं। तद्दर्शनम् अन्यत्र सोपानक्रमे प्रतिपादितम्। इदं तावत् दर्शनम् अन्यत्र सोपानक्रमे प्रतिपादितम्। तर्हि इदं तावद् अवगन्तव्यं भवति यत् अनयोरद्वैतवादि दर्शनयोरपि किमपि महत्त्वपूर्णम् अन्तरं विद्यते। तथैव आचार्य शंकरस्यापि यत् अद्वैत दर्शनमस्ति तद् अद्वैत दर्शनम् अन्तिमे सोपाने प्रतिपादितमस्ति, स्थापितमस्ति। तर्हि अनयोरपि दर्शनयोः किमपि अन्तरेण किमपि भेदेन अवश्यमेव भवितव्यम्। एवं न भवितुमर्हति यत् अनयोर्द्वयोर्दर्शनयोः सर्वथापि सामञ्जस्यं भवेत्, सर्वथापि एकरूपता भवेत् इति न भवितुमर्हति। परन्तु कथं तावत् अनयोर्दर्शनयोर्भेदः करणीयः इति विचारणीयम्, अत्यन्तं विचारणीयम्। किं कारणं तत्र? यतोहि आचार्य शंकरस्य दर्शने एवं प्रोच्यते यत् जगदिदं ब्रह्मणः विवर्तरूपम्। इदं जगत् ब्रह्मणः विवर्तरूपं भवति। विवर्तो नाम तत्र उच्यते सतत्वतो
यथा प्रथा विवर्तयति तर्हि यदा तावत् सतत्वतः अन्यथा प्रथा भवति स भवति परिणामः। यथा दुग्धं दध्याकारेण परिणमते, यथा तावत् सांख्यदर्शने प्रकृतिः बुद्धिरूपेण अहंकाररूपेण परिणमते, विकाररूपेण परिणमते। अतत्वतः अन्यथा प्रथा विवर्तः भवति। यथा तावत् शुक्तिका रजतरूपेण परिणमते भ्रान्तिस्थले, तर्हि अनया रीत्या विवर्त इति पदस्य यथा प्रतिपादनं क्रियते, अर्थविवेचनं क्रियते आचार्य शंकरेण, तस्य शंकराचार्यस्य अनुयायिभिः टीकाकृद्भिः तथा यथा स्वरूपं विवर्तस्य आयाति, किं व्याकरण दर्शनेपि तदेव स्वरूपम् आगमिष्यति विवर्तस्य इति तावत् विचारणीयं भवति। तत्रापि व्याख्यान रूपेण यदा प्रथमं तत्र प्रथमायाः एव कारिकायाः व्याख्यानं यदा क्रियते तत्रैव वाक्यपदीये तत्र व्याख्यानं क्रियते नाम वृत्तिरूपं यद् व्याख्यानम् अस्ति तत्रैव एवं पृच्छ्यते एकस्य तत्त्वादप्रच्युतस्य भेदानुकारेण असत्य विभक्तान्य रूपोपग्राहिता विवर्तः स्वप्न विषय प्रतिभासत्। तर्हि इदं तावद् यल्लक्षणं भवति विवर्तस्य तल्लक्षणं सर्वथा आचार्य शंकर मतानुयायी विवर्त लक्षणेन साम्यं धत्ते। यदि तथा इदं साम्यं धत्ते, पुनश्च तत्र वाक्यपदीयस्य एका प्रसिद्धा महत्वपूर्णा व्याख्या भवति, अम्बाकर्त्री नाम्नी व्याख्या, रघुनाथ शर्मा महोदयैः लिखिता व्याख्या। तस्यां व्याख्यायामपि विवर्तस्य तथैव प्रतिपादनं क्रियते यथा आचार्य शंकर मते विवर्तस्य प्रतिपादनमस्ति। तर्हि यदि तथा भवति चेत् तर्हि वस्तुतः जगतः व्याख्यानं यत् क्रियते, जगतः विवेचनं यत् क्रियते, तद्विवेचनं वस्तुतः शंकर मतानुसारमेव तद्विवेचनं क्रियते। तथा च आचार्य शंकरस्य यः अद्वैतवादः पुनश्च भर्तृहरि प्रतिपादितः यो द्वैतवादः, द्वयोरनयोः किंचित् महदन्तरं तथा न समायते। तर्हि कथम् एतद् अवगन्तव्यम्? किं तदन्तरं भवति? एतत् तावत् वस्तुतः तस्य समाधानं दातुम् अहं न समुपस्थितः, यतोहि तस्य समाधानम् अन्वेष्टुम् इदानीं यावत् अस्य विषये विचारः करणीयः व्याख्याकृद्भिः, वैयाकरणैः, शास्त्राणां ये अध्ययनं कुर्वन्ति, पाठनं कुर्वन्ति, तैरपि एतस्मिन् विषये विचारः करणीयः। यतोहि यदि विवर्तस्य तथैव प्रतिपादनं क्रियते यथा प्रतिपादनम् आचार्य शंकरेण विहितमस्ति, यथा च अत्र वृत्तौ प्रतिपादितमस्ति, तर्हि व्याकरण दर्शनस्य अद्वैत वेदांत दर्शनेन साकम् अत्यन्तम् अंतरं न भवति। परन्तु तत्र अंतरम् आवश्यकम्। कुतः आवश्यकम्? यतोहि तत्र एवं प्रोक्तमस्ति यत् अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं तद् अक्षरं शब्दतत्त्वं भवति। पुनश्च अग्रेपि प्रोच्यते एकत्र अन्यत्र कुत्रचित् शब्द ब्रह्मणि निष्णातः परब्रह्माधिगच्छति।
तर्हि शब्द ब्रह्मणे निष्णातः परब्रह्मादि गच्छति यदि यत् प्रोक्तमस्ति तत्र अवश्यमेव शब्द ब्रह्म परब्रह्मणयोः ब्रह्मणोः कश्चन भेदः आवश्यकः। अत्र दर्शने शब्द ब्रह्मणः अयं सर्वोऽपि विकारः, इदं सर्वमपि जगत् शब्द ब्रह्मणः विकारः। तत्र एकं वाक्यं स्मर्यते मया, नाम रूपे व्याकरवाणी इति प्रतिपादितमस्ति। उपनिषदि आयाति नाम रूपे व्याकरवाणी, तत्र प्रयुक्तमस्ति व्याकरवाणी इति। तत्र व्याकरणं यदुच्यते व्या वि आङ् उपसर्गपूर्वक क्री धातुना व्याकरवाणी व्याकरणं भवति सिद्धं। तथैव अत्रापि सैव धातुः गृहीतः, सैव उपसर्गोऽपि गृहीतः नाम रूपे व्याकरवाणी। तर्हि एवं भवितुमर्हति यत् सा उपनिषत् शब्द ब्रह्मणः एव जगतः अस्य विकार रूपतां प्रतिपादयति। पुनश्च दर्शनं यद् भवति तत्र मुख्यतया त्रयोंशाः भवन्ति। एते त्रयोंशाः पाश्चात्य दर्शनेपि तथा भवन्ति इति अस्माकम् आग्रहः नास्ति। यतोहि पाश्चात्य दर्शनानि तथा सम्यक् विवेचितानि न भवन्ति। यतोहि प्रत्येकं दार्शनिकः स्वकीयम् अन्यमेव दर्शनं प्रतिपादयति। अत्र तु भारते दर्शनस्य सम्प्रदायाः सन्ति। वाक्यपदीये यत् प्रतिपादितमस्ति तस्यैव व्याख्यानं, तस्यैव परिष्करणं, परिवर्धनम् आचार्यैः क्रियते। अनेके आचार्याः तथा कुर्वन्ति। तर्हि व्याकरणदर्शनस्य कश्चन एकः सम्प्रदायः भवति, न्यायदर्शनस्य कश्चन एकः सम्प्रदायः भवति। तर्हि यत् कार्यं गौतमेन न कृतं तत् कार्यं परवर्तिभिः आचार्यैः क्रियते। तथैव सम्प्रदायान्तरेष्वपि भवति, परन्तु तादृशं सौभाग्यं पाश्चात्य दार्शनिकानां नास्ति। अतएव तेषां दार्शनिकानां यदपि दर्शनं भवति तद्दर्शनं तथा सम्यक् सुविचारितं न भवति। पुनश्च तत्र सर्वे अंशाः नैव समायान्ति। परन्तु भारतीय दर्शनेषु प्रमाणमीमांसात्मकः कश्चन ग्रन्थः अंशः समायाति, तत्त्वमीमांसकात्मकः कश्चन अंशः समायाति, पुनश्च नीति आचार मीमांसात्मकः कश्चन अंशः समायाति। यदि तावत् व्याकरणशास्त्रमिदं विचार्यते तर्हि अत्रापि एते त्रयोंशाः समायान्ति। तत्र तावत् इदानीम् अस्माभिः इदं प्रतिपाद्यते यत् कथं तत्र तत्त्वमीमांसात्मकः अंशः समायाति। यतोहि तत्र एतत् प्रतिपादितमस्ति, विचारितमस्ति यत् कथं तावत् अद्वैतवादः समायाति। अद्वैतवादस्यैव प्रतिपादनं तत्र विद्यते। तथा च वाक्यपदीये एव प्रोक्तमस्ति शब्दस्य परिणामोऽयम् इत्यात्माम्नाय विदो विदुः, इत्याम्नाय विदो विदुः। छन्दोभ्य एव प्रथमम् एतद् विश्वं विवर्तते। शब्दस्य अयं परिणामः, अयं सर्वोऽपि विकारः, सर्वमपि इदं जगत् शब्दस्य परिणामः। के वदन्ति एवम् आम्नाय विदः विदन्ति। आम्नायं ये जानन्ति, वेदं ये जानन्ति ते तावत् एवं वदन्ति। तथा च किमायाति, वैयाकरणाः अपि एवं वदन्ति यत् इदं व्याकरणशास्त्रं वस्तुतः आम्नायानुसारि भवति, वैदिकं परम वैदिकं दर्शनं भवति। कुतो न स्यात्?
व्याकरणशास्त्रं वेदस्य मुखरूपं भवति। तर्हि मुखरूपं व्याकरणशास्त्रं प्रधानं दर्शनं भवति। तत्र तावत् अतएव तत्र प्रोक्तमस्ति छन्दोभ्य एव प्रथमम् एतद् विश्वं प्रवर्तते। एतद् विश्वं छन्दोभ्य एव प्रवर्तते। तर्हि अद्वैतवाद प्रतिपादकं भवति इदं दर्शनम्। तत्र अद्वैतवादे एकमेव तत्त्वं भवति। तस्माद् एकस्मादेव तत्त्वात् सर्वमपि इदं जगत् विवर्तते इति तावत् भवति इदं दर्शनम्। आचार्य रामप्रसाद त्रिपाठी महोदयैः पाणिनीय व्याकरणे प्रमाण समीक्षा इति ग्रन्थे प्रस्तावनायां 7 पृष्ठे एवं प्रतिपाद्यते यत् विवर्तभूतं पश्यन्त्यादिकं सर्वं जगत् असत्यं तदुपादानभूतं पराख्यं ब्रह्म सत्यम्। तथा च इदं यत् प्रतिपादनमस्ति त्रिपाठी महोदयानां तस्य अयम् अभिप्रायः भवति। वैयाकरणास्तावत् परा पश्यन्ति मध्यमा वैखरी रूपेण शब्दस्य चतुर्धा विभागं कुर्वन्ति। तत्र या परावाग् अस्ति सा परावाग् एव वस्तुतः शब्दतत्त्वं, सा परावाग् एव शब्दतत्त्वं ब्रह्म भवति। तदेव सत्यमस्ति। विवर्तभूतं यत् सर्वमस्ति पश्यन्ति भवति, मध्यमा या भवति, वैखरी या भवति, तत् सर्वमपि जगत् असत्यं भवति इति तावत् तत्र प्रतिपाद्यते। तथा च वस्तुतः व्याकरणशास्त्रं शब्द ब्रह्मवाद रूपेण प्रतिष्ठितं भवति, किं वा शब्दाद्वैतवाद रूपेण प्रतिष्ठितं भवति। तस्मिन्नेव ग्रन्थे परिशिष्टे द्वितीय परिशिष्टे द्विषष्ट्यधिक-300तमे पृष्ठे आचार्य रामप्रसाद त्रिपाठी महोदयैः ब्रह्मणः द्वैविध्यं प्रतिपादितमस्ति। शब्द ब्रह्म अर्थ ब्रह्म रूपेण, शब्द ब्रह्म अर्थ ब्रह्म रूपेण ब्रह्मणः द्वैविध्यं भवति, परन्तु द्वयोरपि तादात्म्यं, द्वयोः कश्चन भेदः नास्ति। कथं तावत्? तत्रैवं प्रोच्यते अर्थसृष्टिः भवति, शब्दसृष्टिश्च भवति। द्वयोरेव अनयोः मूलं भवति शब्दब्रह्म। अर्थात् अर्थसृष्टिरपि भवति, पुनश्च शब्दसृष्टिरपि भवति। या शब्दसृष्टिः पश्यन्ति मध्यमा वैखरी रूपेण, या तावत् अर्थसृष्टिः बाह्य जगत् रूपेण भवति, सा सर्वापि सृष्टिः या भवति तयोः मूलं भवति शब्द ब्रह्म। तत्र कारणं प्रतिपाद्यते यत् वस्तुतः अन्तः संजल्परूपाया संविद् भवति, तस्यां संविदि शब्दार्थौ सममेव स्फुरतः, अतएव तयोरभेदः भवति। कथं तावत् शब्दार्थयोरभेदः? तत्र कारणमिदं यत् अन्तः संजल्परूपा संविद् भवति। या संविद् प्रत्यवमर्शिनी भवति, सा प्रत्यवमर्शिनी संविदेव सर्वेषामपि व्यवहाराणाम् आधारभूता। तस्यां संविति शब्दोऽपि भासते, शब्दोऽपि स्फुरति, अर्थोऽपि स्फुरति। कदाचिदपि एवं न भवति यत् केवलं शब्द एव स्फुरेत्, किं वा केवलम् अर्थ एव स्फुरेत्। द्वयोरपि स्फुरणं साकमेव भवति। अतएव शब्दार्थयोरभेदः
इति तावत् भवति मतम्। इदं तावत् मतं कथंचित् बौद्ध सिद्धान्तेनापि साम्यं धत्ते। यथा तावत् बौद्धाः विज्ञानवादिनो बौद्धाः एवं वदन्ति यत् एकदा सहोपलम्बनियमात् अभेदो नीलतद्धियोः, नीलस्य नीलज्ञानस्य च सहैव उपलम्भः भवति, एकदैव उपलम्भः भवति, उपलब्धिर्भवति, अत एव द्वयोरभेदः भवति। तथैव अत्रापि कश्चन सिद्धान्तः स्वीकृतो विद्यते इति मह्यं मे प्रतिभाति। तत्र यदि यथा मे प्रतिभाति तत्र यदि कश्चन दोषः अस्ति तर्हि स दोषः उद्घाटनीयः, स परिष्कार्यः। तत्र तावत् परिशिष्टे आचार्य रामप्रसाद त्रिपाठी महोदयैः एवमपि प्रोच्यते, यथा प्रतिपाद्यते, यथा विवेचनं क्रियते, तत्र एवं प्रोक्तमस्ति चिदात्मैव हि देहोऽन्तस्थितमेच्छावशाद् बहिः योगीव निरुपादानम् अर्थजातं प्रकाशयेत्। तर्हि इयं कारिका वस्तुतः व्याकरणदर्शनस्य कश्मीरशैव दर्शनेन साकम् अभेदमिव कुर्वती प्रतिभाति। यतोहि काश्मीरशैव दर्शने इदमेव मानकरूपेण गृहीतमस्ति। अयमेव सिद्धान्तः मानकरूपेण गृहीतः अस्ति। यथा योगी निरुपादानम् अर्थजातं प्रकाशयति, तथैव परमशिवः निरुपादानम् अर्थजातं प्रकाशयति। उपादानं विनैव, किमपि उपादानम् अपेक्षितं न भवति, निरुपादानमेव। अतएव अभिन्न निमित्तोपादानकं तद् उच्यते, तत्तत्त्वं परमशिवरूपं तत्त्वम् उच्यते। तर्हि सः चिदात्मा इच्छावशात् बहिः प्रकाशयति अर्थजातम्। तर्हि अनया रीत्या यत् प्रतिपादनं तदस्ति, तत् प्रतिपादनं कश्मीरशैव दर्शनेपि तथैव प्रतिपादितमस्ति। कश्मीरशैव दर्शनमेपि प्रत्यभिज्ञा दर्शनपदबोध्यं भवति। अत्रापि तयैव रीत्या प्रतिपादनं रामप्रसाद त्रिपाठी महोदयैः कृतमस्ति। तत्र अग्रेपि एवं प्रोच्यते, तथेदमृतं ब्रह्म निर्विकारमविद्यया कलुषत्वमिवापन्नं भेदरूपं विवर्तते। तथा इदम् अमृतं ब्रह्म, इदं ब्रह्म अमृतमस्ति। अमृतं नाम विकाररहितं, परिवर्तनरहितं, विनाशरहितं, निर्विकारं, विकारं न भवति। अविकार्योऽयमुच्यते इति श्रुतिषु प्रतिपाद्यते। अविद्यया कलुषत्वम् आपन्नम् इव भेदरूपं विवर्तते। अविद्यावशात् कलुषत्वम् आपन्नम् इव, यथा अविद्यावशात् कलुषत्वम् आपन्नम् इव भेदरूपं विवर्तते। तर्हि अनया रीत्या यत् प्रतिपादनमस्ति, व्याकरणदर्शनस्य प्रतिपादनं, तत् प्रतिपादनं कथंचित् कश्मीरशैव दर्शनदिशा भवति, कथंचित् तु अद्वैत वेदांत दर्शनदिशा भवति। परन्तु किम् इदं सर्वं प्रतिपादनं सर्वथा सम्यक् भवति इत्यपि आचार्यैः विचार्यते। यथा तावत् वाक्यपदीयस्य द्वितीया कारिका भवति, एकमेव यदां ज्ञातं भिन्नशक्तिभ्यपाश्रयात् अपृथक्त्वेऽपि शक्तिभ्यः पृथक्त्वेनैव वर्तते, पृथक्त्वेनैव वर्तते। तत्र पश्यतु, एकमेव यदाम्नातं, यत् एकमेव आम्नातं तदेव भिन्नशक्तिभ्यपाश्रयात् अपृथक्त्वेऽपि शक्तिभ्यः एका शक्तिर्नास्ति, शक्तिभ्यः बहुवचनं तत्र प्रयुक्तमस्ति।
तर्हि अपृथक्त्वेपि भिन्न शक्ति व्यपाश्रयात् शक्तिभ्यः पृथक्त्वेन इव वर्तते। पृथक्त्वेन इव वर्तते नाम वस्तुतः पृथक्त्वेन नास्ति, परन्तु पृथक्त्वेन वर्तमान इव प्रतीयते, तथा च विवर्तः समयः। आचार्य शंकरस्य यद् दर्शनम् अस्ति अद्वैत वेदांत दर्शनं, तत्र भिन्न शक्ति व्यपाश्रयः नास्ति। कथं तावत् भिन्न शक्ति व्यपाश्रयः भवेत्? पुनश्च अनया रीत्या आचार्य शंकर सिद्धान्तेन कश्चन भेदः अत्र प्रदर्शितः भवति इति मे मतिः, इति अहम् अवगच्छामि। पुनश्च तत्रापि तृतीयापि कारिका भवति। अध्याहितकलां यस्य कालशक्तिमुपाश्रिताः जन्मादयो विकाराः षड्भावभेदस्य योनयः। भावभेदस्य योनयः के भवन्ति? भावभेदस्य कारणीभूताः के भवन्ति? जन्मादयः विकाराः भवन्ति। जन्मादयः विकाराः, तत्र जन्मादयः विकाराः के भवन्ति भो? जायते, अस्ति, परिणमते, वर्धते, उपक्षीयते, नश्यति इति तावत् जन्मादयः विकाराः भवन्ति। तर्हि तत्र पश्यतु, एतेषु षट्सु विकारेषु सत्तापि विकारे एव परिगणिता विद्यते। जायते, अस्ति, अस्ति इति सत्ता प्रतिपादिता भवति। सत्तायाः विकाररूपता आचार्य शंकरस्य दर्शने स्वीकृता भवति इति तु न अहं चिन्तयामि। सत्ता तावत्, यतोहि सच्चिदानन्द इति उच्यते तस्य ब्रह्मणः स्वरूपं, तत्र सत्त्वं सत्ता सर्वत्र अनुस्यूता भवति, परन्तु सा सत्ता विकाररूपेण तत्र गृहीता न भवति। अतएव कथञ्चित् सत्ता द्वैतवाद इत्यपि श्रूयते सिद्धान्तः। अतएव अयं व्याकरण सिद्धान्तः कथञ्चित् आचार्य शंकर सिद्धान्ता भिन्न एव भवेत् इति मह्यम् आभाति। परन्तु कीदृशं तस्य स्वरूपं भविष्यति इति अद्य यावत् मे निश्चयः नास्ति। परन्तु तत्र विचारः करणीयः आचार्यैरपि विद्वद्भिरपि। पुनश्च अनया रीत्या तत्त्वमीमांसा विषयकः सिद्धान्तः कश्चन उपवर्णितः। अत्यन्तं संक्षेपेण प्रमाणमीमांसा विषयकः विचारः अपि प्रतिपाद्यते मया। वैयाकरणानां यद् दर्शनं भवति तस्मिन् दर्शने वस्तुतः आगमस्य प्रामाण्यं, शब्दस्य प्रामाण्यं यथा उच्यते यच्छब्दाः तदस्माकं प्रमाणम्, अर्थात शब्दस्यैव परमं प्रामाण्यम् अस्मिन् मते भवति। अनुमानस्य तु प्रामाण्यं न भवति। अनुमानस्य प्रामाण्यं तु वाक्यपदीये भर्तृहरिणा सम्यक् खण्डितमस्ति। तत्र इयं कारिका सर्वैरपि स्मर्यते बहुधा। यत्नेनानुमितोऽप्यर्थः कुशलैरनुमातृभिः अभियुक्ततरैरन्यैरन्यथैवोपपाद्यते। अथ च तत्रैव एवमपि प्रोच्यते। तत्र अनुमानस्य हस्तस्पर्शादिबान्धेन विषमे पथि धावत अनुमान प्रधानेन विनिपातो न दुर्लभः। तर्हि अनेन रीत्या यथा कश्चन अंधः हस्तस्पर्शेन धावति तर्हि तस्य विनिपातः भवति। तथैव यदि कश्चन तार्किकः अनुमान प्रधानेन गच्छति, अनुमानस्यैव प्राधान्यं स्वीकृत्य गच्छति, तर्हि तस्य विनिपातः दुर्लभः नास्ति, अर्थात् अत्यन्तं सुलभः भवति। तर्हि नैयायिकानां सरणिम् आश्रित्य अनुमानस्य परमं प्रामाण्यं स्वीकृत्य वैयाकरणाः नैव प्रवर्तन्ते। तेषां मते तु वस्तुतः शब्दस्य प्रामाण्यं भवति परमं प्रामाण्यं, प्रत्यक्षस्य च प्रामाण्यं भवति।
अथ च वस्तुतः प्रत्यक्षस्यापि आधारभूतं भवति शब्दरूपं प्रमाणम्। यतोहि प्रोक्तमस्ति वाक्यपदीये एव न चागमादृते धर्मस्तर्केण व्यवतिष्ठते। ऋषीणामपि यज्ञानं तदप्यागमपूर्वकम्। तर्हि ऋषीणामपि एतावद् ऋषयः, ऋषिर्नाम दर्शन, दर्शनाद् ऋषिः प्रोच्यते। तर्हि ऋषीणामपि यज्ञानं भवति तदपि ज्ञानम् आगमपूर्वकं भवति। अर्थात् तत्रापि ज्ञाने आगमस्य प्राधान्यमस्ति। तर्हि आगमस्य परमं प्रामाण्यं प्रत्यक्षस्य आगमात् न्यूनतरं प्रामाण्यं भवति। अतएव प्रत्यक्षं तिरस्कृत्य वस्तुतः आगमः स्वकीयं सिद्धान्तं प्रतिपादयितुं प्रभवति। तर्हि आगमस्य प्रामाण्यं परमं प्रामाण्यं, तदपेक्षया न्यूनतरं प्रामाण्यं भवति प्रत्यक्षस्य, तदपेक्षयापि न्यूनतरं प्रामाण्यं भवति अनुमानस्य। अनुमानस्य वस्तुतस्तु केवलं सहायकत्वमेव भवति। अनुमानं वस्तुतः प्रत्यक्ष सहकारी भवति, शब्द प्रमाण सहकारी भवति। अतएव अनुमानस्य तथा प्रामाण्यं वैयाकरणाः निगृह्णन्ति। तथा च तत्रैव वाक्यपदीये प्रोक्तम् इयं हि मोक्षमाणानाम् अजिह्वा राजपद्धतिः। तर्हि इयं हि मोक्षमाणानाम् अजिह्वा राजपद्धतिः इति प्रतिपादयता भर्तृहरिणा एवं प्रतिपादितं यत् इदं दर्शनं मोक्षप्रदायकं भवति। राजमार्गोऽयम्, इदं अस्य राजमार्गस्य अनुसरणं कुर्वन् जनः मोक्षम् अधिगच्छति। तर्हि तस्यापि प्रक्रिया अस्ति, तस्य विषये न किमपि प्रोच्यते। परन्तु संक्षेपतः एवं मया अस्य दर्शनस्य यथा तत्त्वमीमांसा भवति, यथा तावत् प्रमाणमीमांसा भवति, अनयोर्द्वयोरेव प्रामुख्यं भवति दर्शनेषु। तत्र कथं तत्त्वमीमांसा दृष्ट्या इदं दर्शनम् आचार्य शंकर दर्शनात् पृथक् भवितुम् अर्हति। कथं वा तत्र कश्मीर शैव दर्शनात् इदं दर्शनं पृथक् भवितुम् अर्हति। यद्यपि कश्मीर शैव दर्शनेन सह अस्य अत्यन्तं साम्यमस्ति, तत्र कश्चन सन्देहः नास्ति। कश्मीर शैव दर्शनमपि एवं प्रोच्यते यत् आगमानुसारि दर्शनं भवति, परन्तु सर्वथापि तद्दर्शनेन इदं दर्शनं साम्यमेव धत्ते इत्यपि अहं न चिन्तयामि। परन्तु यथा सर्वदर्शन संग्रह ग्रन्थे एतानि त्रीण्यपि दर्शनानि भिन्न भिन्न दर्शन रूपेण भिन्नेषु सोपानेषु स्थितानि सन्ति, तथैव एतेषां दर्शनानां स्वरूप निर्वचनं कर्तव्यम्। तथैव तावत् तस्यामेव दिशि प्रयासः कर्तव्यः। ये सिद्धान्ताः प्रतिपादिताः सन्ति, केचन तावत् मया अत्र उद्धृताः, तत्रापि विचारः करणीयः। पुनश्च अस्य दर्शनस्य तथा परिष्कारः कर्तव्यः। यतोहि कारिकारूपेण प्रतिपादितं शास्त्रम् अत्यन्तं गभीरं भवति। तस्य या वृत्तिः भवति सा वृत्तिरपि भर्तृहरिणैव प्रणीता अस्ति, अत्रापि सन्देहः अस्ति। अतएव कारिका कर्तुः किं मतमस्ति, वृत्ति कर्तुः किं मतमस्ति, एतदपि सर्वम् अत्र विचारणीयं भवति। कथं कारिकायां सिद्धान्तः समायाति, कथं वा तत्र वृत्तौ सिद्धान्तः परिष्कृतः विद्यते,
एतत् सर्वमपि विचारणीयं भवति। तथा विचारे कृते व्याकरणदर्शनस्य व्याकरणशास्त्रस्य कीदृशं दार्शनिकं स्वरूपम् अस्माकं पुरस्ताद् आगच्छति, कथं च तत्स्वरूपं परवर्तिभिः परिष्कृतं भवति, एतत् सर्वमपि विचारणीयं। मया तु कश्चन दिशानिर्देश एव अस्मिन् व्याख्याने कृतः। एतदेव उक्त्वा अहं विरमामि। धन्यवादाः बहवः अस्मिन् अवसरे मदीयस्य व्याख्यानस्य मह्यं व्याख्यानाय अवसरं प्रदातुं भवद्भ्यः धन्यवादः। नमस्कारः। प्रणामः प्रणामः प्रणामः। भूयो भूयो धन्यवादान् वितरामि। अत्र भवन्तः आचार्याः सच्चिदानन्द मिश्र महोदयाः व्याकरणशास्त्रस्य यः दार्शनिकः अंशः अस्ति तम् अंशं सम्यक्तया उद्घाटितवन्तः। अथ च कस्मिन् अंशे काश्मीरशैवेन सह साम्यं भजते व्याकरणशास्त्रं, कस्मिन् अंशे च भगवतः आदिशंकराचार्यस्य मतेन सह साम्यं भजते, कस्मिन् अंशे बौद्धैः सह साम्यं भजते, अथ च किं वा पार्थक्यं व्याकरणदर्शने वर्तते इति सर्वमपि भवद्भिः पर्यालोचितम् अस्मिन् व्याख्याने। इदं तु स्पष्टतरं जातं यत् व्याकरणमपि एकं दर्शनं वर्तते। व्याकरणशास्त्रे वस्तुतः त्रयोंशाः अस्माभिः दृश्यन्ते। एकः अंशः यत्र शब्दसाधुत्वं प्रतिपाद्यते, सोऽपि अंशः भवद्भिः सम्यक् विवृतः। अपरश्च अंशः शब्दसाधुत्वान्नाख्यानेऽपि कश्चित् परिष्कारांशः वर्तते, सोऽपि अंशः भवद्भिः कश्चित् स्पृष्टः। अथ च व्याकरणशास्त्रे यः दर्शनांशः वर्तते तस्य विवरणं भवद्भिः सम्यक् प्रत्यपादि। अहं भूयो भूयो भवद्भ्यः धन्यवादान् वितीर्य एवमेव अस्मिन् सम्पूर्णानन्द संस्कृत विश्वविद्यालय व्याकरण विभागे भवन्तः सम्बद्धा भवेयुः। अथ च यदा यदा भवन्तः अस्माभिः आकार्येरन् तदा तदा सौमनस्येन अस्मान् उपदिशन्तु स्वकीयं ज्ञानमिति प्रार्थयमानः अवश्यमेव अहम् अग्रे अस्य कार्यक्रमस्य कश्चन प्रश्नोत्तरसंवादः भवेन्। तादृशः अवसरः अत्यल्पः भवति। अनुमतिं यच्छन्ति कर्तुं शक्नुवन्तः। एवम् आचार्यः, इदानीम् आकार्यामि अहम् अस्य कार्यक्रमस्य मुख्यातिथित्वं वहन्तः अस्माकं सौभाग्येन अस्माकं स्नेहेन अत्र उपस्थिताः आचार्याः श्रीनिवास वर्खेडी महोदयाः कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य कुलपतयः अथ च संस्कृत भारत्याः उपाध्यक्षः वहन्तः भारतीय शिक्षण मंडलस्य राष्ट्रीय कार्यकारिणी सदस्याः अथ च नेक यूजीसी इत्यादिषु संस्थासु अपि तत्र तत्र गत्वा संस्कृतस्य ध्वजां तत्र तत्र प्रसारयन्तः देशे विदेशेष्वपि सर्वत्र संस्कृतस्य प्रचारं कुर्वन्तः न केवलं भाषायाः अपितु संस्कृत भाषायां निहिताः ये अंशाः वर्तन्ते, ये केचन दार्शनिकाः अंशाः अथ च अन्येपि सामाजिकाः अंशाः
तान् सर्वान् अपि अंशान् समाजस्य पुरस्तात् उपस्थापयन्तः अत्र भवन्तः आचार्याः श्रीनिवास बरखेडी महोदयाः तान् अहम् अनुरुन्धे यत् ते स्वकीयं स्वकीयेन वचसा अस्मान् आप्लावयन्तु इति। सर्वेभ्यः प्रणामाः। सुहृन्मणयः अस्य सत्रस्य मुख्यवक्तारः दर्शनशास्त्रमर्मज्ञाः अद्य व्याकरणदर्शनमधिकृत्य स्वीयं नूतनं मतम् उपस्थापितवन्तः आचार्याः सच्चिदानन्दमिश्रमहाभागाः, ये च अधुनैव भारतीय अनुसन्धानपरिषदः साचिव्यमपि वहन्ति, तेषाम् अहं मत्पक्षतः तादृशाय विशिष्टाय व्याख्यानकर्मणे अभिवन्दनानि च समर्पयामि। एवम् एतादृशं विनूतनं व्याख्यानम् आयोजितवन्तः मदनुजकल्पाः सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य व्याकरणविभागस्य अध्यक्षाः, नानाशास्त्र कृतभूरिपरिश्रमाः आचार्य ब्रजभूषण ओझा महाभागाः, भवतां श्रमस्य साफल्यम् अनुमोदयन् भवद्भ्यः अभिवन्दनानि। एवं कार्यक्रमस्यास्य संयोजकाः न्यायमीमांसादि शास्त्रदक्षिणाः ज्ञानेन्द्र सापकोट महाभागाः, अन्ये च स्वीय तेजोरूपेण समुपस्थिताः विद्वद्वरेण्याः, वाराणसीयाः विद्वद्वरेण्याः, दूरादेव भवद्भ्यः सर्वेभ्यः प्रणामाः। व्याकरणशास्त्रस्य दर्शनमधिकृत्य आचार्यैः सच्चिदानन्दमिश्रमहाभागैः विशिष्टं व्याख्यानं प्रदत्तं। तत्र किमपि अहं नूतनं संयोजयितुं वा वियोजयितुं वा अशक्तः। तत्र वैयाकरणास्तत्र तावद् वयं नैयायिकाः, यत्र नैयायिकाः तत्र वैयाकरणाः, यत्र उभये तत्र उभये, यत्र उभयेपि तत्र वाराणस्यां तावत् सर्वे सन्ति इत्यतः वयं के इति प्रश्नः मम भवति। अतः सर्वे यदा सर्वे दार्शनिकाः समुपस्थिताः, सर्वे सर्वशास्त्रज्ञाः समुपस्थिताः तदानीं किमपि शास्त्रम् अधिकृत कस्मिन्नपि शास्त्रे अहम् अधिकारी इति वक्तुं न प्रभवामि। अतः दूरात् एव अहं किमपि तद्विषये किमपि न कथयामि। न उचितञ्च भवति यत् तेषां विशिष्टे व्याख्याने किमपि मदीयं कथनं। तैरुक्तम् अहं तु मन्यमानः आसम् शङ्करभगवत्पादानाम् अद्वैतदर्शनस्य विवर्तवादं पुरस्कृत्य खलु प्रवर्तते व्याकरणदर्शनम्। यद्विना प्रक्रिया जगतो यतः विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति स्पष्टैः शब्दैः हरिणा यत् वैयाकरणं मतम् उपदर्शितं, यद्विना च प्रकृतिप्रत्ययविभागमन्तरं कथञ्चिदपि व्याकरणशास्त्रस्य या प्रक्रियाप्रवृत्तिः सा प्रक्रियाप्रवृत्तिर्न सम्भवति। सा च परिकल्पना, प्रकृतिप्रत्ययपरिकल्पना च मायामाश्रित्यैव प्रवर्तते। तत्र अभिन्ने भेदपरिकल्पना तावत् तदाश्रित्य प्रवर्तते इति मन्यमानः अहं
प्रस्थितः तथापि आचार्यैः सच्चिदानन्दमिश्रमहाभागैः एतस्य दर्शनस्य सामीप्यं काश्मीरशैवदर्शनस्य भवति इति सम्यक् प्रतिपादि तद्विषये चर्चापि करणीया इति मे मतिः। अतः विद्वांसः सन्ति केवलं तैः श्रुतं तैः उक्तं किञ्चित् श्रुतं तथापि स्पष्टतायै कश्चन संवादो भवति चेत् उत्तमम् इति मे मतिः। आस्तां तावत् अथ किमप्यहं वक्तुकामोऽस्मि यथा यथा आचार्यैः स्वीयं मतं किञ्चित् उपस्थापितं किञ्चिदिव अन्यदेव किञ्चित् तत्त्वम् अत्र विदुषां विवेचनाय न तु अधिकारेण विदुषां विवेचनाय किञ्चित् उपस्थापयितुम् ईहे अध्यक्षाणाम् अनुमतिः। तत्र भगवता हरिणा एवम् आदौ यथोक्तम् अत्र अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः यतः जगतः इयं प्रक्रिया व्यवहारः अर्थभावेन विवर्तते शब्दतत्त्वमेव अर्थभावेन विवर्तते शब्दतत्त्वं ब्रह्म अर्थभावेन विवर्तते एवञ्च जगतः अयं व्यवहारः कथं यतः जगतः अयं व्यवहारः यस्मादयं जगतः व्यवहारः प्रक्रियाणां व्यवहारः एकनिमेषः परन्तु कस्य जगतः इति प्रश्नः सामान्यतः व्याख्याकारैः सर्वैः अपि बहिर्विद्यमानस्य जगतः अर्थरूपेण अर्थात् घटघटाद् घटपटादि व्यक्तिरूपेण यः व्यवहारः प्रवर्तते जगतो व्यवहारः प्रवर्तते नामरूपाभ्यां व्याकृतरूपेण दृश्यमानस्य अस्य संसारस्य व्यवहारः ततु अर्थरूपेण विवर्तते विवर्तरूपोत्पत्तिः भवति यस्मात् ब्रह्मणः तदेव शब्दरूपम् अत्र अनुसन्धातव्यम् इति तत्र निरूपितम्। किञ्चिदिव विवेचनीयं न जानाम्यहम् अस्माकं तु नैयायिकदृष्ट्या वयं प्रवर्तामहे तत्र यदि वयं पश्यामः शब्दार्थयोः तादात्म्यं प्रतिपादयद्भिः वैयाकरणैः अथवा वैयाकरणदार्शनिकैः शब्दार्थयोस्तादात्म्यं तावत् उच्यते स च अर्थः शब्दश्च न बाह्यः अपि तु बौद्धः एवञ्च बौद्धः यः अर्थः बौद्धश्च यः शब्दः तयोस्तादात्म्यं प्रतिपिपादयिषितमस्ति। अथ च तर्हि विवर्तः कस्य इत्युक्ते शब्दरूपस्य विवर्तः अर्थरूपेण विवर्तः यः वर्तते स च विवर्तः बौद्धो विवर्तो वा व्यावहारिकस्य बाह्यप्रपञ्चस्य विवर्तो वा इति चेत् बाह्यप्रपञ्चस्य विवर्तस्तावत् मायया भवति। यतः माया खलु ब्रह्मणि आश्रिता सती विवर्तयति प्रपञ्चम् तस्मात् अयं बाह्यः घटपटादि व्यक्तिरूपः यः प्रपञ्चः यश्च संसारः स च संसारः मायाशबलित ब्रह्मणः विवर्तः परन्तु यश्च शब्दरूपं तत्त्वं शब्दरूप ब्रह्मणः योऽयं विवर्तः सः अर्थरूपेण विवर्तः स तु बौद्ध एव भवति इति मे भाति। एवञ्च अत्र बाह्यजगतः विवर्तः नोक्तः अपि तु बौद्धजगतः बौद्धप्रपञ्चस्य योऽर्थः स च अर्थः शब्दस्य विवर्तः इति एवं तत्र प्रतिपादितम् इति भाति। अनेन को विशेषः अत्र भवति पश्यत
पाणिनिना तावत् बाह्यार्थप्रपञ्चः तत् तदेव निरूपयन् शब्दप्रपञ्चो भवति इति मतं निराकुर्वता पाणिनिना बाह्यार्थप्रपञ्चसम्बन्धः दूरे कृतः। कथमिति चेत् लोके तावत् क्रियाः सम्भवन्ति, क्रियायां क्रियां कुर्वन्ति कारकम् इति क्रियां कुर्वन्ति कारकाणि बहूनि दृश्यन्ते। यथा लोके तावत् काचित् घटना प्रवृत्ता, तस्यां घटनायां बहूनि कारकाणि भवन्ति। तेषु कारकेषु यथावत् तेषां स्वरूपनिरूपणं वाक्यैः न क्रियते। जानीमो वयं तत्र तावत् वस्तुतः रामेण बाणेन यदा हतो रावणः, हननक्रियायां बाणः यद्यपि करणं कदाचित् वक्तृस्वातन्त्र्येण बाणस्य कर्तृत्वमपि सम्भवति इति वयं जानीमः। तेन किं भवति, बाणो रामबाणेन रावणो हतः अथवा रामबाणः रावणं हन्ति इति प्रयोगः। एवञ्च यद्यपि रामः हन्ति, रामः रावणं हन्ति, बाणोऽपि हन्ति, बाणनिष्ठं यत् वैशिष्ट्यम् अर्थात् बाणे यद् बलमस्ति, रामबाणे यद् बलमस्ति तद् बोधयितुं कदाचित् वक्ता रामं विहाय रामबाणमेव कर्तृत्वेन निरूपयति। एतत् तावत् वयं जानीमः। स्वतन्त्रः कर्ता इति रूपेण स्वातन्त्र्यं कीदृशं क्रिया विवक्षितक्रियाश्रयत्वं व्यापाराश्रयत्वं च स्वातन्त्र्यं भवति इत्यतः बाणेपि तत् सम्भवति। इत्येवं रूपेण कर्ता तावत् न केवलं बाह्यकर्ता अपि तु करणमपि कर्ता सम्भवति, कर्मापि कर्ता सम्भवति कर्मकर्तृस्थले, एवम् अधिकरणमपि कर्ता भवति इति वयं जानीमः। एतत् बहु सरलं, किमपि विशिष्टं नास्ति। तथापि अर्थप्रपञ्चात् अयम् अर्थप्रपञ्चः, विवक्षितः अर्थप्रपञ्चः भिन्नः इति तु निश्चितम्। अत एव विवक्षातः कारकाणि भवन्ति इति निर्दिशता पाणिनिना कारकाणि लोके यानि कारकाणि भवन्ति तानि कारकाणि न सन्ति, अर्थप्रपञ्चे तावत् कारकाणि विवक्षातयो भवन्ति इत्युक्तम्। एवञ्च विवक्षा इति यत् भेदसूत्रं किञ्चित् तत्र निर्दिष्टमस्ति, भेदकं किञ्चित् निर्दिष्टमस्ति। लोक बाह्यप्रपञ्चादपि बौद्धस्य अर्थप्रपञ्चस्य भेदकं किञ्चिदस्ति, तत्र विवक्षा। एवञ्च विवक्षातः पूर्वं यत् कारकं तद् विवक्षानन्तरं तत् कारकमेव भिद्यते। तथा च अर्थप्रपञ्चे यदर्थः निरूपितः स च अर्थः तत् तादृशं च कारकं भिन्नमेव अस्ति, विलक्षणमेव भवति लोकादपि इति दृश्यते। अथ किमुक्तमनेन इत्युक्ते, एवञ्च एतादृशस्य अर्थप्रपञ्चस्य विवर्तः शब्दतत्त्वेन जायते। शब्दतत्त्वं तत्र कारणं। किमर्थमित्युक्ते शब्दमनाश्रित्य शब्दस्वाभाव्यं दूरीकृत्य कोऽपि विवक्षितोऽपि न प्रभवति। शब्दस्वाभाव्यं पुरस्कृत्यैव किञ्चित् विवक्षितुम् अहं प्रभवामि। किञ्चित् विवक्षायां यद्यपि पुरुषस्य स्वातन्त्र्यं तथापि शब्दस्वभावः तन्नियामयति इति तु सत्यम्। अत एव भाषाभेदेन तावत् विवक्षाभेदः सम्भवति। अतः सः स्वातन्त्र्येण कदाचित् भाषायाः स्वाभावं नियमांश्च अतिरिच्य कश्चित् विवक्षातः किमपि वक्तुं न प्रभवति। अत एव भाषास्वाभाव्येन बद्धः पुरुषः विवक्षते किञ्चित्। एवञ्च विवक्षायाः भाषावशत्वात्, वाग्वशत्वात्, शब्दतत्त्ववशत्वात् शब्दतत्त्वेन विवर्तो जायते। तत् विवक्षा तत्र मध्ये प्रवर्तते। इत्येवं रूपेण यत् वस्तुतः वेदान्तदर्शनवत् केवलम् अप्रायोगिकं शास्त्रेण शास्त्रस्य अनुपकारकं किञ्चित् दर्शनं नास्ति। यदिदं दर्शनं पाणिनेर्दर्शनं भर्तृहरिणा विवृतं, भर्तृहरिणा व्याख्यातमेव, न तु पाणिनेरेव दर्शनमिति।
एवञ्च पाणिनेर्दर्शनमिदं पाणिनेः यत् शब्दशास्त्रमस्ति तत् शब्दशास्त्रस्य मूलाश्रयभूतं वर्तते। तद्विना विवक्षातः कारकाणि न भवन्ति, कारकाणि विना शब्दस्वरूपमे न सिद्ध्यति, किमपि अग्रे न प्रवर्तते इत्यतः मूलभूतं यत् दर्शनं तद् दर्शनं पाणिनिना यत् प्रतिपादितं तत् कदाचित् मायावादसम्बद्धं भवतु, कदाचित् न जानामि अहं। तत्तु दर्शनप्रपञ्चे ये आचार्याः सन्ति तेषाम् अधीनं भवति इत्येव किञ्चित् मदीयं मनसि यत् किञ्चित् आगतं तत् विदुषां पुरस्तात् परीक्षार्थम् उपस्थाप्य एतादृशस्य विद्वत्कर्मणः किं वक्तव्यम्, एतादृशे अनूह्ये काले वयं वर्तामहे कोरोना संकटेन सर्वे यदा गृहबद्धाः गृहनिबद्धाः जाताः काले व्याकरणविभागेन गुरुरूपेण विद्वत्कार्यं स्वीकृतं। तत्तु अवश्यमेव एतस्य महत्फलं वर्तते। छात्राः, अध्यापकाः, अन्ये च विद्वांसः प्रेरिताः भवन्ति। ब्रजभूषण ओझा महाभागानां तत् गणसदस्यानां च विदुषां योऽयं प्रयासः स च नितराम् अभिनन्दनीयः। तत् प्रथमं व्याख्यानं दर्शनप्रज्ञा विशदप्रज्ञेन दर्शनशास्त्राध्ययन प्रयुक्त विशदप्रज्ञेन आचार्येण सच्चिदानन्दमिश्रमहाभागेन दत्तं तदिदं अत्यन्तं मुहुर्मुहुः अभिनन्दनं कुर्वाणः विरमामि। प्रणामः प्रणामः प्रणमामि आचार्यान्। भवतां वात्सल्येन वयम् अत्यन्तम् आप्लाविताः स्मः। अत्र भवन्तः सर्वदापि अस्माभिः सह अस्माकं व्याकरणविभागस्य आचार्यमहोदयानाम् उपरिष्टात् सर्वदा वरदहस्तं प्रयच्छन्तः, अस्मासु अपि व्याकरणविभागीयेषु सर्वेष्वपि वरदानं प्रयच्छन्तः सर्वदा भवन्ति। एवमेव स्वरूपं भवतां सर्वदा भवतु इति भगवन्तं विश्वनाथं प्रार्थये। अथ च अस्य कार्यक्रमस्य अध्यक्षं वहन्तः न केवलम् अध्यक्षं वहन्तः अपितु अस्याः व्याकरणदर्शनव्याख्यानमालायाः बीजं येषां हृदि स्फुटं ते अत्र वर्तन्ते। आचार्याः व्याकरणशास्त्रे कृतभूरिपरिश्रमाः न केवलं भारते अपितु संपूर्णे विश्वे व्याकरणशास्त्रस्य विशेषज्ञत्वेन प्रथिताः आचार्याः प्रोफेसर ब्रजभूषण ओझा महोदयाः अत्र अस्यां सभायाम् अध्यक्षं वहन्तः वर्तन्ते। अहं तान् अनुरुन्धे यत् ते स्वकीयम् आध्यक्षं वक्तव्यं प्रदाय अस्मासु अनुग्रहं कुर्वन्तु इति आचार्याः ब्रजभूषण ओझा महोदयाः। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपात्तमहं वन्दे परमानन्दमाधवं। सर्वादौ श्री विश्वनाथं प्रणिपत्य अत्र समुपस्थितानां श्रीचरणेषु प्रणति संततिं समर्पयामि। अत्र जूम माध्यमेन संबद्धाः सन्ति अस्माकं प्रार्थनाम् अंगीकृत्य कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य कुलपतयः, अस्माकं पूज्याः, अस्माकं समेषां शास्त्रज्ञानां श्रद्धास्थानानि, सरलस्वभावाः
प्रायेण व्याकरणे अद्वैत शास्त्रे न्याय शास्त्रे अप्रतिहत गतयः आचार्याः श्रीनिवास बरखेड़ी महोदयाः अत्रैव जूम माध्यमेन सम्बद्धाः अस्माकं निवेदनम् अंगीकृत्य आचार्याः दर्शन शास्त्रे कृतभूरि परिश्रमाः अस्माकं प्रणम्याः अत्यन्तं वैदुष्यं तेषां दर्शन शास्त्रे प्राच्य दर्शने भारतीय दर्शने प्राच्य दर्शने च वर्तते इति वयं सर्वेपि जानीमः। ततोप्यधिकमिदं प्रायेण बहवः विद्वांसः अस्माभिः तत्र तत्र दृष्टाः, तेषां व्याख्यानानि श्रुतानि, तेषां स्वभावोऽपि दृष्टः, किन्तु इदानीं ये खलु मुख्यवक्तारः आचार्याः सच्चिदानंद मिश्र महोदयाः सन्ति, तेषां यथा वैदुष्यं तथैव स्वभावः तथैव सारल्यं तेषां मयि कृपा सदैव भवति। अतः अहमिदानीं तेषां कार्तज्ञं प्रकटयामि। अस्माकं विभागस्य निवेदनम् अंगीकृत्य आदिमं व्याख्यानं प्रदातुं दर्शन विषयकं ते आगताः अस्माकं विभागस्य अस्माकं विश्वविद्यालयस्य सौभाग्यम्। अथ च अस्माकं विभागे बहवः एवं भूताः विद्वांसः नूतनाः नियुक्ताः सन्ति, येषां यशः न केवलं काश्याम् अपितु आविश्वम् इदानीं वर्तते। अस्माकं दिव्य चैतन्य महोदयाः, अस्माकं ज्ञानेन्द्र सापकोटा महोदयाः, अस्माकं बिल्वेश महोदयाः, इमे त्रीणि रत्नानि व्याकरणे इदानीं लब्धानि सन्ति। तत्र गौरवं वर्तते यशः भवति पूर्वकुलपतीनां शुक्लमहोदयानां। तेषाम् आशिषा सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य अयं व्याकरण विभागः इदानीं राराष्ट्री नात्र संसीति लेशः। अन्ये च अस्माकं मित्रमणयः अत्र समुपस्थिताः सन्ति। अग्रजाः अर्थशास्त्रज्ञाः दिनेश गर्ग महोदयाः, तेषामपि स्वागतम् अभिनन्दनम् अहं करोमि। अन्ये च बहवः ये केचन अपि सम्बद्धाः सन्ति, भवतां समेषां विदुषां स्वागतम् अभिनन्दनं। भवद्भिः सर्वैः समयः दत्तः, महान् उपकारः अस्माकम्। अनेन व्याजेन अस्माकम् इदं व्याकरणशास्त्रं नूनमेव वर्धते। अस्माकं किञ्चित् निवेदनमस्ति, विशिष्य अत्र सच्चिदानंद मिश्र महोदयानां सकाशे। अस्माकं यस्तावदयं विषयः वर्तते व्याकरणस्य दार्शनिकं स्वरूपम्, अयमेव विषयः प्रायेण 1 वर्षं यावद् अनुवर्तते। इदं पूर्वं मया क्वापि न घोषितं। कारणं किमस्ति? वयं सर्वेपि जानीमः, दर्शनशास्त्रं च पठामः। यदा अयं विषयः आगच्छति दर्शनं किं, तदा लक्षणं परिभाषा उच्यते। दृश्यते अनेन दर्शनं, दृष्टिः दर्शनम्, अर्थात् तच्छास्त्रं दर्शनं भवति येन शास्त्रेण वस्तुतत्त्वम् अस्माभिः ज्ञायते। तच्च वस्तुतत्त्वं भिन्नदृष्ट्या भिन्नं भिन्नं दर्शनेषु प्रतिपादितम्। अतएव हरिः वदति तस्य अर्थवाद रूपाणि निश्चित्य स्वविकल्पजा एकत्वीनां द्वैतीनां प्रवादा बहुधा मता। यद्यपि वैमत्यं वर्तते, वस्तु स्वरूपे विभेदः भाति इव न तत्र विभेदः। यदि वस्तुतः सर्वत्रैव वस्तुभेदः तत्त्वभेदः, तर्हि सर्वेपि भ्रान्ताः स्युः। अतः नैयायिकेन यत्किमपि उक्तं, सांख्येन किमपि उक्तं, अद्वैतवादिना किमपि उक्तं, विशिष्टाद्वैतवादिना किमपि उक्तं, सर्वेषां मूलं वेदे वर्तते। वेदः एव मूलं। ततः एव सर्वाणि दर्शनानि सर्वेपि उपायाः पन्थानः समायाताः। अतएव हरिणा प्रोक्तम् उपेय प्रतिपत्त्यर्थाः उपायाः
अव्यवस्थिताः उपायाः नाना भवितुमर्हन्ति किन्तु उपेयः प्राप्तव्यः उद्देश्यं सर्वेषाम् एकमेव अस्ति दुःख निवृत्तिः। अतएव क्वचित् क्वचित् यदा अन्ये पृच्छन्ति भो यदि भारतीय दर्शनस्य ऐक्यं तर्हि मतभेदः मार्गभेदः बहवः दृश्यते कथम् ऐक्यं किन्तु दुःख निवृत्तिः सर्वेषां प्रयोजनं तत्रापि तस्य भिन्नं भिन्नं नाम दर्शनेषु वर्तते मोक्षः निर्वाणः कैवल्यम् इत्यादि शब्दैः तत्र तत्र अभिधानं कृतमस्ति किन्तु अस्माकं मुख्यम् उद्देश्यं किमस्ति अस्माकं विश्वविद्यालयस्य एकः आचार्यः इदानीं वर्तते अस्माकम् अग्रजः आचार्यः विजयपाण्डे महोदयः बहुभ्यः वर्षेभ्यः प्राक् स वाक् परीक्षां दातुं भारतीय दार्शनिक परिषदि गतः तदा तत्र विशेषज्ञैः सह पृष्टः भो भवान् किमर्थम् अत्र आगतः व्याकरणं तु दर्शनं नास्ति तदा तेन उत्तरं दत्तं दर्शनानामपि दर्शनम् इदं व्याकरणं तदा कश्चन परिहासः तत्र जातः किमस्ति दर्शनेषु यत्किमपि प्रमाणं प्रमेयं विविच्यते तत्सर्वं व्याकरणेन यदि विविच्यते तर्हि व्याकरणमपि दर्शनम् अत्र इदानीं मुख्य वक्ता बहु सम्यक् भाषितं मह्यम् अत्यन्तं रोचते सन्ति लोके बहूनि व्याकरणानि बहव्यः भाषाः सन्ति तासां भाषाणाम् अनेकानि व्याकरणानि सन्ति संस्कृत भाषायाः अपि अनेकानि व्याकरणानि सन्ति किन्तु सर्वमपि व्याकरणं दर्शनम् इति वक्तुं न शक्यते किन्तु पाणिनीयं यद् व्याकरणं तद् दर्शनं भवति व्याकरणसूत्रेषु दर्शनस्य अंशाः बीजरूपेण सन्ति ते च अंशाः तपरस्तत्कालस्य इति सूत्रे भगवता पतञ्जलिना उद्घाटिताः सन्ति इदानीम् अस्माभिः अन्यत् किमपि न वक्तव्यमस्ति केवलम् इदमेव वक्तव्यं यथा आचार्यैः प्रणीतं प्रोक्तं यदि केवलं शब्दानां साधुत्वम् असाधुत्वं वा उच्यते व्याकरणेन भाषा कथम् अहं वदेम एतावन् मात्रं यदि प्रयोजनं व्याकरणस्य तर्हि व्याकरणं निरर्थकं स्वयमेव भगवान् भाष्यकारः वदति व्यतिरेकोऽपि दृश्यते शास्त्रे कृत प्रयत्नाः अप्रवीणाः अकृत प्रयत्नाश्च प्रवीणाः अर्थात यैस्तावत् सम्यक् व्याकरणम् अधीतं स सम्यक् भाषां वक्तुं नार्हति अतः भाषा शिक्षणं यदि केवलं तर्हि व्याकरणस्य आवश्यकता नास्ति बहव्यः एवं विधाः तत्र बोली इति शब्देन उच्यन्ते भाषाः तत्र व्याकरणं नास्ति भावानाम् आदानं प्रदानं च भवति अतः अस्यापि व्याकरणस्य शास्त्रस्य किमपि अनितर साधारणम् अवश्यं फलं वक्तव्यं तच्च फलं मोक्षः यथा अन्येषां दर्शनानां मोक्षः प्रयोजनं भवति तद्वद् अस्यापि दर्शनस्य प्रयोजनं मोक्षः मोक्षस्य स्वरूपं किं भिन्नं भिन्नं सर्वैः दर्शनैः प्रतिपाद्यते तत्रापि अहं न गच्छामि इदानीं प्रवक्त्रा सर्वमपि उद्घाटितम् अत्र शब्दतत्त्वमेव ब्रह्मतत्त्वं कालशक्तिः मायाशक्तिः अद्वैतदर्शनेन कथं साम्यम् अस्ति नास्ति काश्मीर दर्शनेन साकं साम्यं कथम् अस्ति नास्ति यथा अन्येषु दर्शनेषु प्रमेयः पदार्थः कश्चन एकः भवति अन्तिमः अथवा द्वौ पदार्थौ भवतः बहवः भवतः तत्र अस्माकम् आग्रहः नास्ति व्याकरणेऽपि वस्तुतः प्रमेयः शब्दतत्त्वं प्रमाण विषये अपि चर्चा अस्ति प्रत्यक्षं प्रमाणं शब्दः प्रमाणम् अनुमानस्य प्रामाण्यं खण्डितं तर्कस्य प्रामाण्यं खण्डितं कैश्चिद् वैयाकरणैः अनुमानस्यापि प्रामाण्यम् अङ्गीकृतं कथम् अङ्गीकृतं बहुत्र चर्चा वर्तते अस्माभिः भवतां पुरतः किं निवेदनं किमर्थम् इदम् आयोजनम् अस्माभिः कृतं
यतो हि दर्शन परिषदः सदस्याः संजाताः सन्ति अस्माकं पूज्याः मिश्र महोदय। अहं किम् इच्छामि, यथा न्याय दर्शनस्य एकः कश्चन प्रकरण ग्रन्थः अस्ति, यम ग्रन्थम् अधीत्य कश्चनपि जनः दर्शनस्य मार्गं जानाति। यथा पदार्थाः कति, प्रमाणानि कति, कथं वा ज्ञानं भवति, कथं एकविंशति दुःखानां ध्वंसः भवति, कश्चन क्रमः वर्तते। व्याकरणं दर्शनमस्ति इति अस्माभिः ज्ञायते। तस्य मुख्यः ग्रन्थः वाक्यपदीयम् इत्यपि ज्ञायते। किन्तु वाक्यपदीयम् अधीत्य कश्चनपि जनः व्याकरणे कति पदार्थाः, कति प्रमाणानि, किं वा प्रमेयं, विवर्तः, विवर्तवादः, परिणामवादः वा झटिति अवगन्तुं न शक्यते। अतः अस्माकं इयं समयः वर्तते, इयम् इच्छा वर्तते, तत्र दर्शन परिषदा अस्माकं विभागेन च सम्मिल्य कश्चन एवं भूतः व्याकरण शास्त्रे प्रकरण ग्रन्थः भवेत्। यथा शब्द सिद्धि यदा अस्माभिः क्रियते तदा कश्चन क्रमः भवति। इदं सूत्रं लगति, इदं वार्तिकं लगति, तत्र इदं वचनं न प्रवर्तते, सम्यक् अवज्ञानं भवति। यथा वेदांत दर्शनं पश्यन्तु, वेदांत सारः यदा पठ्यते वस्तुतः तथा क्रमः तत्र नास्ति, सत्यमहं वदामि। किन्तु यदा वेदांत परिभाषा पठ्यते तदा कश्चन क्रमः वर्तते। तेन सम्यक् प्रमाण निरूपणं, प्रमेय निरूपणं अस्माकं सम्यक् ज्ञानं जायते। किन्तु वेदांत सारः आदौ यदा अस्माभिः पठ्यते तदा प्रमाणस्य, प्रमेयस्य वा तथा क्रमः तत्र न दृश्यते। मुख्यं यत् प्रतिपाद्यं तदादौ एव प्रतिपादितम् इति मम भाति। किन्तु वेदांत परिभाषायां तथा नास्ति। मीमांसा दर्शनं यदा वयं पठामः तत्र मीमांसा न्याय प्रकाशः, अर्थ संग्रहः अधिकम् अहं न वचामि। यथा अन्येषु दर्शनेषु प्रमाण प्रमेय निरूपणाय ते प्रकरण ग्रन्थाः रचिताः सन्ति, येन अल्पीयसा कालेन अस्माभिः तस्य दर्शनत्वं, तस्य प्रतिपाद्यं, तस्य प्रमेयं, तस्य प्रमाणम् अवगम्यते। तद्वदेव व्याकरण शास्त्रेपि कश्चन तथा भूतः गद्यात्मकः कश्चन ग्रन्थः भवेत्, येन सद्यः अस्माभिः प्रमाणस्य, प्रमेयस्य परिचयः कर्तुं शक्यते। वाक्यपदीय ग्रन्थः महान् ग्रन्थः। तत्र तावन्तः विषयाः सन्ति, यथा ज्योतिर्विदः कालनिरूपणं कुर्वन्ति, अन्ये दिशानिरूपणं कुर्वन्ति। किन्तु अहं मन्ये यादृशं कालनिरूपणं वाक्यपदीये वर्तते तादृशं निरूपणं क्वापि नास्ति। किन्तु स महान् ग्रन्थः, अस्माकं कृते तादृशः ग्रन्थः अपेक्षते यथा तर्कसंग्रहः, मीमांसा न्याय प्रकाशः। एवं भूतः कश्चन व्याकरण दर्शनस्य कश्चन ग्रन्थः भवेत्, तदा अस्माभिः सम्यक् व्याकरण दर्शनम् अवगन्तुं शक्यते। मञ्जूषायामपि यद्यपि ब्रह्मणः निरूपणं, प्रक्रियायाः निरूपणं, कथं विवर्तः, एतत् सर्वं निरूपितं, किन्तु झटिति तत्रापि अवगन्तुं न शक्यते। केवलं शब्दप्रमाणम् अधिकृत्य सर्वेपि अग्रे सरन्ति, किन्तु वस्तुतः आदौ निरूपणीयं व्याकरणे कति प्रमाणानि, कति पदार्थाः, कति द्रव्याणि, के गुणाः, एतेषां सुष्ठु निरूपणम् अस्माभिः क्वापि ग्रन्थे न वाप्यते। यदा ओतो गुणवचनादि सूत्रम् आगतं तदा गुणस्य निरूपणं, क्वचित् द्रव्यस्य असत्त्वं यदा आगतं तदा द्रव्यस्य निरूपणं। किन्तु दार्शनिकः कश्चन व्याकरणस्य ग्रन्थः भवेत्, तस्य कृते काचित् प्रयोजना भवेत्, यत्र सम्मिल्य वयं कार्यं कुर्मः वर्षद्वये वा एकस्मिन् वर्षे तादृशं ग्रन्थं दद्मः, यं ग्रन्थम् अधीत्य कश्चनपि जनः व्याकरण दर्शने,
भ्रान्तो न भवेत्। एतदर्थम् अस्माभिः चिन्तितम् अमुमेव विषयम् अधिकृत्य आबरसम्। तत्र इदानीं भवतां व्याख्यानं जातम्। अग्रिमं व्याख्यानं ललित कुमार त्रिपाठी महोदयानां भवेत्। अस्माकं समीहा वर्तते। एवमेव दक्षिणदेशे अस्माकं बहूनि मित्राणि सन्ति। पद्मनाभ महोदया सन्ति, चंद्रशेखर महोदया सन्ति, पुनः अन्येपि बहवः एवं भूताः सन्ति। नैयायिकाः बहवः वेदान्तिनः तत्र सन्ति। तेषां यथाक्रमं व्याकरणं कथं दर्शनं वक्तुं शक्यते न वा शक्यते, व्याकरणे कति पदार्थाः दार्शनिकाः के सन्ति, अनन्तरं तत्र मोक्षः कथं, मोक्षस्वरूपं किं, ब्रह्मणस्वरूपं किं, शब्दस्य स्वरूपं किं। यथा एकः विषयः तत्र शब्द ब्रह्म परब्रह्म इदं मतं नागेशस्य। शब्द ब्रह्म एव परब्रह्म तत्र भेदो नास्ति इति मतं हरेः इति तत्र समायाति। शब्द ब्रह्मणः अनित्यत्वम् इच्छन्ति नागेशाः, किन्तु शब्द ब्रह्मणः सर्वथा नित्यत्वम् इच्छन्ति भर्तृहरिवर्याः। एवं रूपेण बहुधा निरूपणं तत्र वर्तते। किन्तु अस्माकम् इच्छा इयमेव, एतदर्थमेव इदं कार्यम् अस्माभिः आरब्धं। यद्यपि अस्माकं मनसि बहु आसीत्, बहूनां योजनं कर्तव्यं, किन्तु मध्ये काश्यां यदा कदा किञ्चित् अन्येपि विषयाः आगच्छन्ति, तदर्थमपि वयं सर्वे प्रयतामहे। किन्तु अस्माकं सौभाग्यं तादृशानां विदुषाणाम् अत्र व्याख्यानं जातं। ये वस्तुतः साधवः शास्त्रज्ञाः, अस्माकं येषु सर्वथा श्रद्धा अस्ति, येषां जीवने क्वचिदपि पक्षपातः नास्ति। पक्षपातः अस्ति चेत् न्याये तथा भूताः मिश्रमहोदयाः अत्र आगत्य अस्माकं विभागं स्वीयेन व्याख्यानेन पूतवन्तः। पुनश्च अस्य युगस्य ऋषयः महर्षयः युगद्रष्टारः अस्माकं पूज्याः श्रीनिवास बरखेड़ी महोदयाः महतीं कृपां विधाय अत्र आगताः। अस्माकं सौभाग्यम्, अस्माकम् इदं पुण्यं। वस्तुतः अस्य श्रेयः ज्ञानेन्द्र सापकोटा महोदयानामस्ति। तेषामेव सत्प्रयासेन इदं सर्वं कार्यं भवति। अतः विभागीयानां सर्वेषां कार्तज्ञं प्रकटय्य अत्रैव अहं विरमामि। धन्यवादाः अध्यक्ष महोदयाः। अस्माभिः शास्त्राध्यापनकाले एवं बह्व्यः समस्याः अनुभूताः। यत् तत्र यत्र व्याकरणदर्शनस्य विषयः समागच्छति, अथ च पुरतः स्थितः छात्रः तस्मिन् विषये सामान्य ज्ञानमपि न स्थापयति, तस्मिन् काले तस्य सूत्रस्य अथवा तस्याः पङ्क्तेः व्याख्यान प्रसंगे भूरिशः विषयाः अस्माभिः एकस्यामेव पङ्क्तौ कदाचित् वक्तव्याः भवन्ति। अथापि कदाचित् सः छात्रः सम्यक्तया नावगच्छति इति कृत्वा अस्माभिः अध्यापने महान्तः क्लेशाः व्याकरणदर्शनस्य सामान्यज्ञानाभावेन अनुभूयन्ते। अतः एतादृशं ग्रन्थं लब्ध्वा वस्तुतः न केवलं छात्रसमुदायः उपकृतो भविष्यति, प्रत्युत सम्पूर्णोऽपि समाजः यः व्याकरणशास्त्रेण सम्बद्धः वर्तते सर्वोऽपि उपकृतः स्यात्। एतादृशस्य ग्रन्थस्य आविष्काराय इयं व्याख्यानमाला अत्र भवतां मनसि स्फुरिता, तस्य बीजं तत्र स्फुटितम् इति कृत्वा इमे आचार्याः वस्तुतः अस्य युगस्य ऋषिकल्पाः, येषां हृदि सर्वेषां यः क्लेशः सः कथं समाधातव्यः इति विषयः स्फुरितः इति कृत्वा तेषां हृदयम् अथ च तान् आचार्यान् अहं पुनः पुनः
अभिवन्द्य अस्य कार्यक्रमस्य सहसंयोजक महोदयान् श्रीमतः बिल्वेश कुप्पा शास्त्री महोदयान् अहम् अनुरुन्धे प्रार्थये यत् ते अत्रागत्य औपचारिकं धन्यवादज्ञापनम् उपस्थापयन्तु इति। आचार्याः कुप्पा बिल्वेश महोदयाः। मन्ये बिल्वेश महोदयानां गृहे नेटवर्क समस्या वर्तते। अहमेव धन्यवादज्ञापनम् औपचारिकम् उपस्थापयामि। अस्य कार्यक्रमस्य प्रथमं यद् व्याख्यानं तत्र व्याकरणदर्शनस्य स्वरूपम् उपस्थाप्य अस्मान् उपकृतवतः आचार्यान् अहं धन्यवादैः सभाजयामि। अथ च अस्य कार्यक्रमस्य मुख्यातिथित्वं वहन्तः अस्मासु अत्यन्तं स्नेहं कुर्वन्तः अथ च अस्माकम् अभिभावकाः ऋषिकल्पाः आचार्याः कालिदास संस्कृत विश्वविद्यालयस्य कुलगुरवः आचार्यः श्रीनिवास बरहेडी महोदयाः अस्मिन् कार्यक्रमे उपस्थिताः, अत्यन्तं सरलतया उपस्थिताः, सकृन्निवेदनेनैव उपस्थिताः इति कृत्वा इतोपि अग्रेपि तत्र भवताम् आचार्याणाम् एवमेव सान्निध्यम् अस्माभिः लप्स्यते इति प्रार्थयमानः तेभ्योऽपि कार्तज्ञं वितरामि। अस्य कार्यक्रमस्य अध्यक्षं वहन्तः प्रोफेसर ब्रजभूषण ओझा महोदयाः, येषां हृदि समेषामपि वैयाकरणानां छात्राणाम् अथ च अध्यापकानाम् आचार्याणां न केवलं वैयाकरणानाम् अपितु अन्येषां दार्शनिकानामपि आचार्याणां ये तत्र तत्र दर्शनप्रसङ्गे व्याकरणदर्शनमिति नाम्ना श्रुतवन्तः स्युः, अथ च व्याकरणदर्शनस्य दर्शनत्वं कीदृशमिति येषां मनसि जिज्ञासा उदयात् तेषाम् उत्तरं च तैः नैव लभ्येत सरलतया। तादृशाः अत्यन्तं दुःखसन्तप्ताः ये केचन विद्वांसः जिज्ञासवः अस्मिन् लोके वर्तन्ते, तेषां सर्वेषामपि समाधानाय अयं कार्यक्रमः येषां हृदि स्फुरितः एतादृशाः दयालवः आचार्याः ब्रजभूषण ओझा महोदयाः अस्य कार्यक्रमस्य अध्यक्षं वहन्ति इति सौभाग्यम् अस्य कार्यक्रमस्य। अग्रेपि इमं कार्यक्रमं भवताम् आदेशेन वयं संवत्सरं यावत् अथवा यावत्पर्यन्तम् इदं नवनीतं नैव अस्माभिर्लभ्येत, व्याकरणदर्शनस्य तत्त्वरूपं नवनीतं तावत्पर्यन्तम् इमां व्याख्यानमालां भवताम् आदेशेन वयम् अग्रे सारयामः। तत्र भवताम् आशीर्वादः अथ च निर्देशनं सर्वदा भविष्यति इति मन्यमानः तत्र भवतामपि अहं कार्तज्ञं प्रकटयामि। एवञ्च अस्मिन् कार्यक्रमे समुपस्थिताः अन्ये महानुभावाः अस्मद्विश्वविद्यालयीयाः महान्तः आचार्याः अर्थशास्त्र विशेषज्ञाः आचार्याः दिनेश गर्ग महोदयाः तेषामपि अहं कार्तज्ञं विवरमि। अथ च ये केचन आचार्याः वाराणस्याः अथ च अन्येभ्यः विश्वविद्यालयेभ्यः संस्कृत विश्वविद्यालयेभ्यः आधुनिक अन्य विश्वविद्यालयेभ्यश्च व्याकरण दर्शन विषयं ज्ञातुम् अत्र उपस्थिताः सन्ति। अस्माकं केषाञ्चिदपि प्रार्थनां स्वीकृत्य अत्र उपस्थिताः सन्ति। तेभ्यः सर्वेभ्योऽपि अहं कार्तज्ञवचनैः सभाजयामि। एवं ये केचन अस्माकं विभागीयाः आचार्याः वर्तन्ते, आचार्य कुप्पा विल्वेश महोदयाः अथ च आचार्य दिव्यचेतन ब्रह्मचारी महोदयाः अथ च विजेन्द्र आर्य महोदयाः, नितिन आर्य महोदयाः, ते सर्वेपि अस्मिन् कार्यक्रमे
समेकिताः एकत्र भूताः अथ च अस्य कार्यक्रमस्य यान्त्रिकसञ्चालने सततं प्रयत्नरताः इदानीमपि वर्तन्ते। तेभ्योऽपि अहं धन्यवादान् वितीर्य अस्य कार्यक्रमस्य समापनम् अध्यक्षमहोदयानाम् अनुज्ञया एकेन मङ्गलश्लोकेन चिकीर्षामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। सभी को प्रणाम। सर्वेभ्यो नमो नमः। प्रणामः प्रणामः प्रणामः। मुख्यातिथिभ्यः प्रणामः। रिकॉर्ड